पड़बंतो नामानि प्रमद भरसिंधो निपतिता स्मरण तो वरद कथयंतो गुणकथा चरण तो ये भक्ता स्वयं खलु रमंते परममु न हम धन्यान मन्ये समधिगता सर्वा भेलशितां गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरुदयाम् भवत्पादाम्भोजस्मरणरसिको नाम निवहानहं गायं गायं कुहचन विवत्स्यामि विजने

मुनिप्रौढारूढा धा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुचो नारदमुखा चरन्तीशस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्पीता भवतु मम सैव प्रशमये दशे शक्लेशौघं न खलु हृदि सन्देहकणिका न वचनं नैगमवचो भवेन्मिथ्या पुरुषवचनप्रायमखिलम् भवद् भक्तस्तावत् प्रमुख मधुरत्वद् गुणरसात् किमप्यारूढा चे परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमल परिबोधो दयमिलन महानन्दाद्वैतम दिशति केमत प्रात्यम विधूयक्लेशान्मे कुरुचरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूता दिव्याधि प्रसभ चलिते मामक हृदय तदीय तद्रूप परम सुख यथा विस्मर्यास दुरुपशम पीड़ा परिभवा मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनो भवत्स्नेहिसोऽहं सुबहुपरितप्ये च किमिदम् अकीर्तिस्ते मा भूत्परदगदभारं प्रशमयन् भवद्भक्तो सम् झटिति कुरु मां किमुक्तैर्भोयोभ्येस्तव हि करुणा यावदुदीयादहं तावद्देवप्रहितविविधार्थप्रलपितः पुरःक्लृप्ते पादेवरदतवनेष्यामि दिवसा यथाशक्तिव्यक्तं नतिनुतिनिषेवा विरचयन्